जावा मध्ये बफरेड् रीडर उपयुज्य उपयोक्तृभ्यः इन्पुट् प्रापकं प्रोग्राम इतीदं प्रति विद्यमानेऽस्मिन् पाठे भवद्भ्यः स्वागतम् अस्मिन् पाठे वयं जावा मध्ये उपयोक्तृभ्यः इन्पुट् प्रापणम् इन्पुट्स्ट्रीम्रेडर अपि च बफरेड् रीडर इतीमे ज्ञास्यामः पाठमिमम् अनुसर्तुं भवन्तः एक्लिप्स उपयुज्य सरलं जावा प्रोग्राम रचयित्वा कम्पैल् कर्तुं रन् कर्तुं च जानीयुः तथा जावा अस्य डेटा टाइप इतीदम् अपि जानीयुः न ज्ञातं चेत् तत्सम्बद्धपाठार्थम् अधो निर्दिष्टं जालपुटं पश्यन्तु www.spoken tutorial.org वयमत्र उबुन्तु 11.10 जेडीके 1.6 एक्लिप्स इदे 370 इतीमानि उपयुञ्ज्महे वयमधुना किं नाम बफरेड् रीडर इति पश्यामः इदमेकम् इन्पुट्स्ट्रीम् तः अक्षराणि पठितुम् उपयुज्यमानं क्लास् अस्ति इदम् अक्षराणाम् अर्रे अथवा पङ्क्तीः पठितुं सम्यक् मार्गं दर्शयति बफरेड् रीडर इदम् उपयोक्तुं क्लास् त्रयं java.io पैकेज तः इम्पोर्ट् करणीयम् तत् क्लास् त्रयं तु एवमस्ति आयोएक्सेप्शन इन्पुट्स्ट्रीम्रेडर अपि च बफरेड् रीडर इति वयं पैकेज इतीमानि तथा क्लास् इम्पोर्ट् करणम् इतीदम् आगामी पाठे पश्यामः इन्पुट् इतीदं कथं प्रापणीयम् इति अधुना पश्यामः उपयोक्तृभ्यः प्राप्यमाण इन्पुट् यानि सन्ति तानि स्ट्रिंग प्रकारे वर्तन्ते इदम् अस्माभिः सम्यक् डेटा टाइप अस्मै टाइप कास्टेड् करणीयम् अर्थात् परिवर्तनीयम् उपयोक्तृभ्यः इन्पुट् प्रापणीये प्रोग्राम रचनासन्दर्भे इदमधिकृत्य इतोप्यधिकं वयं ज्ञास्यामः बफरेड् रीडर इतीदं कथमुपयोक्तव्यम् इति पश्यामः क्लास् त्रयस्य इम्पोर्ट् करणानन्तरम् इन्पुट्स्ट्रीम्रेडर अस्य ऑब्जेक्ट् एकं रचयितव्यम् तथा बफरेड् रीडर अस्यापि ऑब्जेक्ट् एकं रचयितव्यम् प्रोग्राम यदा लिखामः तदा अस्य विषये अधिकं ज्ञास्यामः अतः एक्लिप्स प्रति गच्छामः अहं पूर्वे एव इन्पुट बफरेड् रीडर इति क्लास् एकम् उद्घाटितवान् अस्मि java.io पैकेज इतीदम् इम्पोर्ट् कुर्वन्तः प्रारम्भं कुर्मः तदर्थं क्लास् अस्य पूर्वे इम्पोर्ट् स्पेस् java.io.स्टार् इति टङ्कयित्वा सेमिकोलन् नुदतु इन्पुट्स्ट्रीम्रेडर बफरेड् रीडर अपि च आयोएक्सेप्शन इतीमानि क्लास् इम्पोर्ट् सम्भवति अधुना वयं बफरेड् रीडर इदं मेन् मेथड् अस्यान्तः उपयुञ्ज्महे कथमपि बफरेड् रीडर इदम् अस्माभिः उपयुज्यते चेत् आयोएक्सेप्शन इतीदं थ्रो करणीयमेव अतः मेन् मेथड् अस्यानन्तरं दक्षिणतः थ्रोस् आयोएक्सेप्शन इति टङ्कयतु तत् किम् इति पश्यामः एक्सेप्शन नाम जावा मध्ये अयोचितकाले भवनीयदोषाः एक्सेप्शन दोषान् परिहर्तुं थ्रोस् कीवर्ड् इतीदम् उपयुञ्ज्महे थ्रोस् इतीदम् एक्सेप्शन हैंडलिंग मध्ये उपयुज्यमानं कीवर्ड् अस्ति एक्सेप्शन दोषः सर्वथा भवत्येवेति यदा ज्ञायते तदा कीवर्ड् इदम् उपयुञ्ज्महे यदा वयं बफरेड् रीडर इतीदम् उपयुञ्ज्महे तदा एक्सेप्शन दोषाः भवत्येव एक्सेप्शन दोषान् निर्बन्धितुं वयं थ्रोस् आयोएक्सेप्शन इतीदम् उपयुञ्ज्महे एक्सेप्शन हैंडलिंग इतीदं प्रति वयम् आगामी पाठेषु ज्ञास्यामः अधुना वयम् इन्पुट्स्ट्रीम्रेडर अस्य ऑब्जेक्ट् एकं रचयाम तदर्थं मेन् मेथड् मध्ये इन्पुट्स्ट्रीम्रेडर स्पेस् isr समं न्यू स्पेस् इन्पुट्स्ट्रीम्रेडर इति टङ्कयतु ब्रेकेट् मध्ये सिस्टम् डॉट् इन् इति लिखित्वा सेमिकोलन् टङ्कयतु इन्पुट्स्ट्रीम्रेडर इतीदं जावा मध्ये उपयोक्तृभ्यः इन्पुट् प्रापणार्थम् उपयुज्यमानः क्लास् अस्ति सिस्टम् डॉट् इन् इतीदं जावा कम्पैलर अस्मै उपयोक्तृभ्यः कीबोर्ड द्वारा इन्पुट् प्राप्तुम् आदिशति सिस्टम् डॉट् इन् अनेन प्राप्तम् इन्पुट् यदस्ति तत् इन्पुट्स्ट्रीम्रेडर अस्य ऑब्जेक्ट् मध्ये एव तिष्ठति तदनन्तरं बफरेड् रीडर अस्य ऑब्जेक्ट् एकं रचयाम अतः बफरेड् रीडर स्पेस् br समं न्यू स्पेस् बफरेड् रीडर इति टङ्कयित्वा पेरन्थिसिस् स्थापयतु पेरन्थिसिस् मध्ये इन्पुट्स्ट्रीम्रेडर अस्य ऑब्जेक्ट् इदम् अर्थात् isr इति टङ्कयतु अधुना उपयोक्तृभ्यः इन्पुट् प्राप्तुम् इदम् isr साहाय्यं करोति ऑब्जेक्ट् मध्ये मूल्यसङ्ग्रहं कर्तुं बफरेड् रीडर साहाय्यं करोति isr तु इदं मूल्यं बफरेड् रीडर ऑब्जेक्ट् अस्मै सङ्ग्रहणं कर्तुं पास् करोति
अधुना उपयोक्तृभ्यः इन्पुट् प्राप्तुं प्रारम्भं कुर्मः वयमादौ उपयोक्तृभ्यः स्ट्रिंग इतीदं प्रदातुं वदाम अतः स्ट्रिंग प्रकारस्य वेरियेबल् रचनां करोतु स्ट्रिंग स्पेस् स्ट्र् इति टङ्कयित्वा सेमिकोलन् स्थापयतु अधुना उपयोक्तृभ्यः तेषां नाम प्रदातुं वदतु सिस्टम् डोट् आउट डोट् प्रिंटल्न इति टङ्कयतु पेरन्थिसिस् अस्यान्तः डबल कोट्स् मध्ये Enter your name इति टङ्कयित्वा सेमिकोलन् स्थापयतु स्ट्रिंग प्रकारस्य इन्पुट् प्राप्तुं स्ट्र् समं बीआर डोट् रीडलाइन् इति टङ्कयित्वा पेरन्थिसिस् सेमिकोलन् च स्थापयतु रीडलाइन् इति मेथड् उपयोक्तृभिः दत्तं इन्पुट् इदं गृह्णाति अधुना वयम् इंटिजर प्रकारस्य इन्पुट् इदं गृह्णीयाम अतः इन्ट् प्रकारस्य वेरियेबल् एकं रचयतु इन्ट् n इति टङ्कयित्वा सेमिकोलन् स्थापयतु उपयोक्तृभ्यः तेषां वयः प्रदातुम् आज्ञापयतु तदर्थं सिस्टम् डोट् आउट डोट् प्रिंटल्न इति टङ्कयित्वा पेरन्थिसिस् अस्यान्तः डबल कोट्स् मध्ये Enter your age इति टङ्कयित्वा सेमिकोलन् टङ्कयतु इन्पुट् प्राप्तुम् अन्यदेकं स्ट्रिंग प्रकारस्य स्ट्र्1 इति वेरियेबल् एकं रचयतु इन्पुट् प्राप्तुं स्ट्र्1 समं बीआर डोट् रीडलाइन् इति लिखित्वा पेरन्थिसिस् सेमिकोलन् च टङ्कयतु अधुना इदम् इंटिजर डेटा टाइप अस्मै परिवर्तयितुं n समं इंटिजर डोट् पार्सेइंट ब्रेकेट् मध्ये स्ट्र्1 इति टङ्कयित्वा सेमिकोलन् स्थापयतु इंटिजर एकं क्लास् अस्ति तथा पार्सेइंट तु मेथड् अस्ति मेथड् इदं ब्रेकेट् मध्ये दत्तम् आर्ग्युमेण्ट् इदं इंटिजर अस्मै परिवर्तयति वयमधुना नमे तथा अगे आभ्यां फलितं प्रदर्शयामः सिस्टम् डोट् आउट डोट् प्रिंटल्न इति टङ्कयतु डबल कोट्स् मध्ये the name is प्लस् स्ट्र् इति टङ्कयित्वा सेमिकोलन् स्थापयतु अग्रिमपङ्क्तौ सिस्टम् डोट् आउट डोट् प्रिंटल्न इति टङ्कयतु ब्रेकेट् अस्यान्तः डबल कोट्स् मध्ये the age is प्लस् n इति टङ्कयित्वा सेमिकोलन् स्थापयतु सञ्चिकां रक्षतु तदर्थं Ctrl S नुदतु प्रोग्राम् इदं रन् करोतु तदर्थं Ctrl F11 नुदतु फलिते भवतः नाम पृच्छ्यते भवतः नाम टङ्कयतु अत्र अहं रामु इति टङ्कितवान् अस्मि Enter नुदामि अधुना फलिते भवतः वयः पृच्छ्यते अतः अत्र अहं 20 इति दत्त्वा Enter नुदामि वयं the name is रामु तथा the age is 20 इति फलितं प्राप्नुमः वयम् उपयोक्तृभ्यः इन्पुट् कथं प्रापणीयमिति ज्ञातवन्तः पाठेऽस्मिन् वयम् इन्पुट्स्ट्रीम्रेडर इतीदं प्रति बफरेड्रेडर इतीदं प्रति अपि च स्ट्रिंग डेटा टाइप तः अन्यत् डेटा टाइप प्रति परिवर्तयितुं ज्ञातवन्तः स्वाभ्यासार्थं फ्लोट एकं बाइट एकं तथा कैरेक्टर् एकमिति इन्पुट् इमानि उपयोक्तृभ्यः प्रापयित्वा फलिते दर्शयतु तथा सङ्ख्यामेकाम् इन्पुट् रूपेण गृहीत्वा तां 3 अनेन विभाजयित्वा फलिते दर्शयतु अधिकविवरणार्थं http:// spoken-tutorial.org/whatisaSpoken-tutorial इति जालपुटं पश्यन्तु इदं स्पोकन् ट्युटोरियल् परियोजनां विवृणोति यदि भवतां समीपे उत्तमं बैण्डविड्थ नास्ति तर्हि एतत् अवचित्य पश्यतु स्पोकन् ट्युटोरियल् टीम पाठमिमम् उपयुज्य कार्यशालां चालयति ये ऑनलाइन परीक्षायाम् उत्तीर्णतां यान्ति तेभ्यः प्रमाणपत्रमपि ददाति अधिकविवरणार्थं contact@spoken-tutorial.org इति अणुसङ्केते सम्पृच्यताम् स्पोकन् ट्युटोरियल् प्रोजेक्ट् तु तल्क् तो a टीचर इति परियोजनायाः भागः अस्ति इमं प्रकल्पं राष्ट्रियसाक्षरता मिशन् इति संस्था ICT MHRD भारतसर्वकार इत्यस्य माध्यमेन समर्थितवती अस्ति अधिकविवरणार्थं http:// इत्यत्र पश्यन्तु अनुवादकः प्रवाचकश्च विद्वान् नवीन् भट्टः उप्पिनपट्टनं धन्यवादः